ॐ श्री गकार गणेश अष्टोत्तर अष्टोत्तरशतनामावली ॐ गकार रूपाय नमः ॐ गणेशाय नमः ॐ गणपण्डिताय नमः ॐ गणनीयाय नमः ॐ गणाय नमः ॐ गण्याय नमः ॐ गणनातीतसद्गुणाय नमः ॐ गगनादिकसृजे नमः ॐ गङ्गासुताय नमः ॐ गङ्गासुताचिताय नमः ॐ गङ्गाधरप्रीतिकराय नमः ॐ गवीसेड्याय नमः ॐ गदावहाय नमः ॐ गदाधरसुताय नमः ॐ गजपज्यात्मककवित्वदाय नमः ॐ गजास्याय नमः ॐ गजलक्ष्मीपतये नमः ॐ गजवाजिरदप्रभाय नमः ॐ गङ्गानिरतशिक्षाकृते नमः ॐ गणितज्ञाय नमः ॐ गणोत्तमाय नमः ॐ गण्डदानाञ्चिताय नमः ॐ गन्त्रे नमः ॐ गगनव्यापकाय नमः ॐ गम्याय नमः वों गमनादिविवर्जिताय नमः वों गण्डदोषहराय नमः वों गण्डभ्रमद्भ्रमरकुण्डलाय नमः ॐ गतिदाय नमः वों गतागताग्नाय नमः ॐ गतमृत्यवे नमः ॐ भवाय नमः ॐ गन्धप्रियाय नमः ॐ गण्डोपलसमाकृतये नमः ॐ गन्धवहाय नमः ॐ गन्धसिन्दूरभृङ्गाय नमः ॐ गन्धादिपूजिताय नमः ॐ गव्यभोक्त्रे नमः ं गर्दादिसन्नुताय नमः वों गरिष्ठाय नमः वों गरभिदे नमः वों गर्वहराय नमः वों गरलभूषणाय नमः वों गविष्टाय नमः वों गज्जितरवाय नमः ॐ गभीरहृदयाय नमः ॐ गजिनेन नमः ॐ गलत्कुष्ठुहराय नमः ॐ गर्भप्रदाय नमः ॐ गर्भरक्षकाय नमः ॐ गर्भधाराय नमः ॐ गर्भवासिज्ञानप्रदाय नमः ओं गरुत्मत्तुल्यजवनाय नमः वों गरुडध्वजवन्दिताय नमः ॐ गयेडिताय नमः ओं गयाश्राद्धफलदाय नमः ॐ गयाकृतये नमः वों गदाधरावतारिणे नमः वों गन्धर्वनगरार्चिताय नमः ॐ गन्धर्वगानसन्तुष्टाय नमः ॐ गरुडाग्रजवन्दिताय नमः ॐ गणरात्रसमाराज्याय नमः ॐ गर्हनस्तुतिसाम्यतिये नमः ॐ गत्ताबनाभये नमः ॐ गप्यूतिदीर्घतुण्डाय नमः वों गभस्तिमते नमः वों गर्हिताचारदूराय नमः वों गरुडोफलभूषिताय नमः वों गजारिविक्रमाय नमः वों गन्धमूषकवाजिने नमः वों गताश्रयाय नमः वों गवेशनीयाय नमः वों गहनाय नमः वों गहनस्तमुनिस्तुताय नमः वों गवयच्छिदे नमः वों गण्डकविदे नमः वों गह्वारापदवारणाय नमः वों गजदन्तायुधाय नमः वों गजद्रिपुघ्नाय नमः वों गजकन्निकाय नमः ओं गजचर्मामयचेत्रे नमः वों गणाध्यक्षाय नमः वों गणार्चिताय नमः वों गनिकावर्तनप्रीताय नमः वों गच्छते नमः वों गन्धफलिप्रियाय नमः वों गन्धकादिरसादीशाय नमः वों गणकानन्ददायकाय नमः वों गर्ह्यतुच्छनुपत्रे नमः वों गण्डकीगाहनोत्सुकाय नमः वों गण्डूशीकृतवाराशये नमः वों गरिमालगिमादिदाय नमः वों गवाक्षवस्सौधवासिने नमः ॐ गर्भिताय नमः ॐ गर्भिणीसुताय नमः वों गन्धमादनशैलाभाय नमः ॐ गण्डभेरुण्डविक्रमाय नमः ॐ गदिताय नमः वों गद्गदारावसंस्तुताय नमः ॐ गह्वरीपतमे नमः ॐ गजेले नमः ॐ गरीयसे नमः ॐ गज्जे गजेजेय नमः ॐ गतभिदे नमः ॐ गदितागमाय नमः ॐ गर्हणीयगुणाभावाय नमः ॐ गङ्गाधिकशुचिपदाय नमः ॐ गणनातीतविद्याश्रियाय नमः ॐ बलायुष्यादिद्रायकाय नमः